नमस्कारस्ते फलेषु कदाचन मा कर्मफलहेतुर्भो मा ते सङ्गोऽस्त्वपि कर्मणि पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्या प्रयुक्तम् अस्यामि प्रयतात्मनः ध्यायतो विषयपुंसः सङ्गस्तेषुपजायते सङ्गसञ्जायते कामः कामात् क्रोधो विजायते क्रोधभवति सम्मोहः सम्मोहात् स्मृतिभ्रंशः स्मृतिभ्रंशः बुद्धिनाशः बुद्धिनाशः प्रणश्यति ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवंवसा काम एष क्रोध एष रजोगुणं समुद्भवः आशानो महापाप्मा विद्येन विभवैर्नम् अभयं सत्त्वसंस्कृति ज्ञानयोगं विदस्ति दानं दमयज्ञेषु स्वाध्यायस्तपाचलम् अहिंसा सत्यमक्रोधः त्यागशान्तिरपैशुनम् दया भूतेषलोलुप्तम् मार्जवं नीरजापरम् तेजस्समादृशि अद्रोहो न मानिता भवन्ति सम्पदं देवी अभिजातस्य भारत दम्भो दर्पोऽभिमानस्य क्रोधाकारस्य अज्ञानं च विजातस्य पार्थसम्पदमासुरी